इदानीं किं निर्विकल्पकं सविकल्पकं चेति ज्ञानं द्विविधं प्रत्यक्षज्ञानं द्विविधम् इत्युक्तं तत्र निर्विकल्पकज्ञानं किं वैयाकरणमते नास्ति इत्यपि उक्तम् इदानीं बौद्धमते सविकल्पकज्ञानं नास्ति इत्युच्यते तेषां एवं सविकल्पकज्ञानं नास्ति इत्युक्ते सविकल्पकप्रत्यक्षं नास्ति इत्याशयः सविकल्पकज्ञानस्य प्रत्यक्षत्वं प्रमाणत्वं च नाङ्गीक्रियते इति प्रमात्वम् इत्येव सौगदास्तु निर्विकल्पकमेव प्रत्यक्षम् आश्रित्य सविकल्पकस्य प्रमाणत्वं प्रत्यक्षत्वं च नास्ति इत्याहुः प्रत्यक्षत्वं नास्ति इत्युक्ते तत्र किं परोक्षत्वम् अस्ति इत्यपि नाशयः इति उक्तं तेन किं विवक्षितमिति नावगतम् इत्युक्ते प्रत्यक्षत्वं नास्ति इत्युक्ते अवश्यं परोक्षत्वं भवति खलु तथा ज्ञानं स्वीक्रियते चेत् आचार्यैः रेकार्ड् मध्ये एवम् उक्तं प्रत्यक्षत्वं नास्ति किन्तु परोक्षत्वमपि नास्ति भ्रमत्वमस्ति इति आशयः इत्युक्तम् इत्युक्ते परोक्षप्रमा इति नास्ति इति परोक्षज्ञानं परोक्षत्वं भवेत् खलु प्रत्यक्षत्वं नास्ति इत्युक्ते परोक्षत्वं भवेदेव प्रमा इति नास्ति इति स्वीक्रियताम् तावदेव प्रत्यक्षत्वं नास्ति इति कथं वक्तुं शक्यते इति तस्य प्रथमं खण्डनम् अनन्तरं प्रमात्वं वक्तव्यम् इति उच्यते तदपि अयुक्तम् इत्युक्ते प्रमात्वम् एवं प्रत्यक्षत्वम् उभयं सविकल्पकज्ञाने नास्ति इति यदुच्यते तदयुक्तं तस्य प्रत्यक्षतया लोकसिद्धस्य सविकल्पकज्ञानस्य निषेधे लोकविरोधात् तदुक्तं चन्द्रशब्दाभिधेयत्वं शशिनो यो निषेधति स एव सविकल्पस्य प्रत्यक्षत्वं निवारयेत् इति चन्द्रशब्दाभिधेयत्वं केवलं चन्द्रे एव शशिनः चन्द्रशब्दाभिधेयत्वं नास्ति इति यदि उच्यते तर्हि सविकल्पकस्य तेनैव तथा तादृशेन किं बुद्धिमता एव सविकल्पस्य प्रत्यक्षत्वं वारयितुं शक्यते इति उपहासः क्रियते एवम् इत्युक्ते सविकल्पस्य अवश्यं प्रत्यक्षत्वं वक्तव्यं तद् लोकसिद्धं भवति इति अनुभवसिद्धम् अस्ति इति इत्याशयः इदानीं प्रमात्वमपि तत्र वक्तव्यम् इत्युच्यते किञ्च सविकल्पकानन्तरमेव अर्थक्रियादर्शनात् तस्य अर्थक्रियाकारित्वलक्षणं प्रमाणत्वं दुर्निवारम् तेषां रीत्या बौद्धमतरीत्या अर्थक्रियाकारी अविसंवादिविज्ञानं प्रमाणम् इति तेषां लक्षणं वर्तते किम् लक्षणबोधकवाक्यं वर्तते तत्र किम् अविसंवादित्वम् अर्थक्रियाकारित्वमेव प्रमात्वं तर्हि तादृश अर्थक्रियाकारित्वं सविकल्पकज्ञानानन्तरमेव दृश्यते निर्विकल्पकज्ञानानन्तरं न दृश्यते इति कृत्वा सविकल्पकज्ञानस्य अवश्यं प्रमात्वम् अङ्गीकर्तव्यम् इति अर्थक्रियाकारित्वं सविकल्पकस्य एव दृश्यते सविकल्पकानन्तरं दृश्यते इति न अर्थक्रिया सविकल्पकानन्तरं दृश्यते अर्थक्रिया तु सविकल्पकज्ञानोत्तरमेव दृश्यते इति कृत्वा अर्थक्रियाकारित्वम् अवश्यं सविकल्पकस्यैव इति सविकल्पकानन्तरमेव अर्थक्रियादर्शनात् तस्य अर्थक्रियाकारित्वलक्षणं प्रमाणत्वं दुर्निवारम् ननु अर्थक्रियाकारित्वम् इदानीं तदुपरि उच्यते तथा नास्ति अर्थक्रियाकारित्वं तत्र नास्ति एव इति बौद्धैः उच्यते चेत् तत्र तस्य खण्डनमपि क्रियते ननु अर्थक्रियाकारित्वम् अस्य अर्थतो अतिविप्रकर्षाभावात् दैवागतमेव दैवात् तथा सम्भवति इति कृत्वा तत्र अर्थक्रियाकारित्वं नास्ति भो इति इत्युक्ते सविकल्पकज्ञानानन्तरं अर्थक्रिया दृश्यते तावदेव सविकल्पकज्ञानस्य अर्थक्रियां प्रति किं कारणत्वं नास्ति एव इति दैवात् दृश्यते एवं नाम अतिविप्रकर्षाभावात् तत्र किं विप्रकर्षः इत्युक्ते अव्यवहितोत्तरं दृश्यते तावता कारणत्वम् इति नास्ति न काकतालीयन्यायेन योजनीयमिति आशयः खलु काकतालीयन्यायेन अव्यवहितोत्तरं दृश्यते इत्येतावता तत् कार्यकारणभावो वर्तते इति भ्रमः जायते वस्तुगत्या नास्ति
ननु अर्थक्रियाकारित्वम् अस्य अर्थतो अतिविप्रकर्षाभावात् दैवागतमेव न स्वाभाविकम् स्वाभाविकं नास्ति इत्युक्ते अर्थक्रियाकारित्वं प्रति अस्य कारणत्वं स्वाभाविकं नास्ति इति आशयः नियमेन इति यथाहुः तत्र उदाहरणमपि यच्छन्ति ते यथाहुः अभिधावतोः मिथ्याज्ञानाविशेषेऽपि विशेषोऽर्थक्रियां प्रति इति मणिप्रदीपे न मणिप्रभायां प्रदीपप्रभायां च मणिबुद्धिः इत्युक्ते मणिप्रभायां मणिभ्रमः एवं प्रदीपप्रभायां मणिभ्रमः द्वयोः जातश्चेत् इदानीं द्वयोरपि मणिप्रभा मणेः यः प्रकाशः मणेः या प्रभा एवं तस्यां प्रभायां मणित्वभ्रमो जातः कस्यचित् एवमेव प्रदीपप्रभायामपि प्रदीपस्य प्रभायां मणित्वभ्रमः अन्यस्य इदानीं द्वयोरपि ज्ञानयोः मिथ्याज्ञानत्वम् अवश्यम् इत्युक्ते भ्रमत्वम् अवश्यं वर्तते भ्रमत्वविशेषः तत्र नास्ति भ्रमत्वम् अस्त्येव किन्तु अर्थक्रियायां तत्र विशेषः अस्ति इत्युक्ते प्रदीपप्रभायां यस्य मणिभ्रमः जातः तस्य क्रिया अर्थक्रिया इत्युक्ते सफलक्रिया न भवति किन्तु मणिप्रभायां यस्य मणिबुद्धिर्जाता तस्य अर्थक्रिया सफला इत्युक्ते सफलक्रिया भवति इति अस्य तात्पर्यं किम् इत्युक्ते मणिं लभते इति कृत्वा तस्य मणिप्रभायां मणित्वबुद्ध्या यः ग्रहीतुं गच्छति तस्य तु मणिः लभ्यते तत्र मणिरस्ति खलु इति इत्युक्ते मणिप्रभा ज्ञानं मणिप्रभाविषयकज्ञानं मणिग्रहणार्थं नोपयुज्यते वस्तुगत्या इत्युक्ते कारणत्वं तस्य नोपपादयितुं शक्यते किन्तु कुत्रचित् मणिप्रभाज्ञानेनापि मणिग्रहणं सम्भवति कुत्रचित् न नियमेन भवति मणिप्रभायां मणिबुद्धिरुत्पन्ना चेत् तत्र मणित्वस्य तत्रैव खलु तत्रैव इत्युक्ते यत्र भ्रमः भवति तत्रैव एवं मणिप्रभायां यदि मणिबुद्धिर्जाता तर्हि मणिः अवश्यं लभ्यते प्रदीपप्रभायां यदि मणिबुद्धिर्जाता तर्हि मणिः अवश्यं न लभ्यते इति कृत्वा मणिप्रभादर्शनं किं मणिग्रहणार्थं कारणं भवति इति न वक्तुं शक्यते इति यथा तद्वदेव सविकल्पकज्ञानस्य कुत्रचित् सविकल्पकज्ञानेन अर्थक्रिया दृश्यते इति तावदेव न तु अर्थक्रियाकारित्वं सविकल्पकज्ञानस्य इति तज्जातं मणिप्रदीपप्रभयोर्मणिबुद्ध्याभिधावतोः मिथ्याज्ञान अविशेषेऽपि विशेषो अर्थक्रियां प्रति इति वस्तुतस्तु अयं विकल्प इदानीं तस्य इतोपि तत्र अनुमान प्रदर्श्य कः वदति बौद्धो वदति वा मीमांसकः वदति बौद्धः वदति तस्य खण्डनम् अग्रे आगच्छति इतः परं कर्तव्यम् एवं वस्तुतस्तु अयं विकल्पः इदानीम् अत्र अनुमानप्रदर्शनेनापि नाम तस्य किं सविकल्पकज्ञानम् अर्थक्रियाकारी न भवति इत्यत्र अनुमानमपि प्रदर्श्यते वस्तुतस्तु अयं विकल्पो मिथ्या विकल्पः इत्यनेन सविकल्पज्ञानं स्वीकर्तव्यं विकल्पो मिथ्या अवस्तुभूतसामान्यादिविषयत्वात् इति चेत् इति अग्रे तर्हि अनुमानप्रकारः एवं विकल्पः इत्युक्ते सविकल्पकज्ञानं मिथ्या अवस्तुभूतसामान्यादिविषयत्वात् अवस्तुभूतसामान्यादिविषयत्वं नाम सामान्यं तेषां मते सामान्यादीनां सामान्यविषये इदानीम् उच्यते सामान्यं गोत्वादिकं तस्य अवस्तुभूतत्वमस्ति इत्युक्ते सामान्यम् इदानीं गोत्वं स्वीक्रियते चेत् तस्य तद्भिन्नभिन्नत्वम् एव गोत्वम् इत्यनेन उच्यते इत्युक्ते गोभिन्नभिन्नत्वम् अपोहरूपम् इति उच्यते एवं तस्य अपोहरूपत्वादेव अवस्तु भवति तद् अभावश्च तन्मते असन् एवं तर्हि अवस्तुभूतस्य सामान्यादेः एव अत्र सविकल्पकज्ञाने
विषयीकरणं भवति इति कृत्वा अवस्तुभूतसामान्यादिविषयत्वात् सविकल्पकज्ञानं मिथ्या इति अनुमानेन किं साधयन्ति। वस्तुतस्तु अयं विकल्पः मिथ्या अवस्तुभूतसामान्यादिविषयत्वात् इति चेत् मैवम् अनुमानविकल्पस्यापि अप्रामाण्यप्रसङ्गात् इति। सविकल्पज्ञानम् इत्येव साक्षात् पक्षकृतः इत्युक्ते सविकल्पकत्वावच्छिन्नम् अत्र किं पक्षः तर्हि सविकल्पकत्वम् अनुमानादिष्वपि वर्तते। तर्हि प्रकृतम् अनुमानम् इत्युक्ते यः अनुमानप्रकारः उक्तः सः अनुमानमपि तदनुमानमपि किम् अप्रमाणं भवति इति आशयः। एवं सर्वत्रापि अस्ति सविकल्पकत्वं तत्र अस्ति एवम् इति कृत्वा अनुमानात् निर्विकल्पकं तु अवश्यं न भवति, सविकल्पकमेव भवति। तर्हि एतादृश अनुमानप्रकार किम् अनुमानात् जायमान अनुमितिः अवश्यं किं भ्रमे एव भवति, तस्य प्रमाणत्वं नास्ति एव इति। प्रमाणत्वं प्रामाण्यं न स्यात् इति। अनुमानविकल्पस्यापि अप्रामाण्यप्रसङ्गात् इति एकम्। अनुमानविकल्पस्य इत्युक्ते अनुमान रूप सविकल्पकज्ञानस्य अनुमान इत्युक्ते अनुमितिः इति आशयः। अनुमितिरूप सविकल्पकज्ञानस्य अप्रामाण्यं स्यात् इत्युक्ते प्रमात्वं न स्यात्। एवं द्वितीयं दूषणं सामान्यादेः वस्तुत्वस्य साधयिष्यमाणत्वात् च। सामान्यादिकम् अवस्तुभूतं नास्ति, तर्हि हेत्वभावः अपि तत्र वक्तुं शक्यते। इदानीं द्वितीयं दूषणं किमर्थं कृतम् इत्युक्ते अत्र सविकल्पकत्वं पक्षतावच्छेदकमिति त्यक्त्वा नाम प्रत्यक्षत्वविशिष्टसविकल्पकत्वमिति वा तथा पक्षकरणे अनुमाने दोषः नास्ति खलु। तथैव अनुमित्यात्मकं वस्तुगत्या किं भवति, अनुमितेः प्रमात्वं तेन वक्तव्यम्। एवम् अनुमितेः प्रमात्वं वक्तव्यम्। यतः प्रमाणद्वयं सः स्वीकरोति किल, प्रत्यक्षम् अनुमानं चेति प्रमाणद्वयं स्वीकरोति। तर्हि अनुमितिः भ्रमः, अनुमितिः सर्वापि भ्रमः इति न वक्तव्यम्। तस्मात् सविकल्पकज्ञानं प्रमा न इति केन अभिप्रायेण इत्युक्ते प्रत्यक्षस्थले एव प्रत्यक्षत्वविशिष्टं सविकल्पकं प्रमा न इत्येव इति वक्तुं शक्यते। तदर्थम् उच्यते हेत्वभावो वर्तते इति। किमर्थम् उच्यते ज्ञायते वा? बौद्धस्य आशयः कः? किमर्थं सः तथा वदति इत्युक्ते सविकल्पकज्ञानस्य मिथ्यात्वं किमर्थं वदति इति। सविकल्पकज्ञानस्य मिथ्यात्वं तदेव उक्तरीत्या सविकल्पकज्ञानं सर्वं मिथ्या इति तस्य मतं न। प्रत्यक्षज्ञानं सत् सविकल्पकं न भवति। विकल्पांशे प्रत्यक्षज्ञानं मिथ्या। प्रत्यक्षज्ञानं विकल्पविषये प्रमाण भवति इति उच्यते। प्रकारीभूतधर्माः ये भवन्ति तद्विषये प्रमाण इति तस्य मतं। कुतः? तदेव अनुमितेर्विषये न। अनुमितिस्तु सविकल्पकमपि प्रमा भवतु। यतः किमर्थं तेन तथा उच्यते इत्युक्ते इन्द्रियेण किल प्रत्यक्षज्ञानं जायते। इन्द्रियस्य तादृशमेव सामर्थ्यं किं सन्निकृष्टवस्तु केवलं वस्तुमात्रग्रहणे सामर्थ्यं। तत्र ये धर्माः अस्माकं भासन्ते ते तु सर्वे स्वबुद्ध्या कल्पिताः इति वासनावशात् भासन्ते इति उच्यते। यदि एवं नोच्येत तर्हि येषां सा वासना नास्ति तेषामपि तत्सर्वं भासेत। तथा च अतीव बालस्य इदमिदानीं प्रपञ्चं पश्यतः तस्यापि चक्षुसन्निकृष्टो वर्तते। परन्तु तेन चक्षुषा सन्निकृष्टे सति यादृशं ज्ञानं जायते तदपेक्षया अस्माकं तत्र चक्षुसन्निकृष्टे सति इतोपि अनेके प्रकाराः तत्र भासन्ते। एतत् कथम् इति विचार्यमाणे अस्माकं तद्विषये अनेकाः कल्पनाः वर्तन्ते पदार्थानां विषये। तर्हि एताः कल्पनाः स्वयमेव अस्माकं किम् अन्तः विद्यमानाः वासनाविशेषवशात् तत्र यस्य या वासना तदनुसारेण अनेके धर्माः तत्र भासन्ते इत्येव भविष्यति।
एतत् सर्वम् इन्द्रियवशात् भासते इति न वक्तुं शक्यते इति। इन्द्रियस्य तेन सह सन्निकर्षः एव नास्ति। एवञ्च एतादृशं ये विकल्पांशाः तत्र भासन्ते तत्सर्वम् अस्माभिः स्वयमेव स्वबुद्ध्या योज्यमानाः। इदं मया दृष्टं, कथं दृष्टम् इत्युक्ते वर्णनं करोति, एवमेवं दृष्टमिति। किन्तु अत्रापि वासना सह कृत इन्द्रियसन्निकर्षस्य अपेक्षा अस्ति खलु। इन्द्रियसन्निकर्षं वासना सह कृत इन्द्रियसन्निकर्षः अपेक्षते इत्येव, परन्तु इन्द्रियसन्निकर्षं विनापि केचन अंशाः भासन्ते खलु। इन्द्रियसन्निकर्षं विना भासन्ते चेत् तत्र प्रत्यक्ष व्यवहारः विचारणीयं सत्यम्। अतः विचारणीयम् इन्द्रियसन्निकर्षं विना भासन्ते वा इति पृष्टे इदानीं पश्यन्तु, इन्द्रियसन्निकर्षेण भासते इत्यपि केन बौद्धेन वक्तव्यं, विज्ञानवादिना तु न। विज्ञानवादिनां तु तत्र सर्वं विज्ञानात्मकमेव, तत्र इन्द्रियसन्निकर्षः इत्येव बाह्यपदार्थ एव नास्ति वस्तुगत्या। तर्हि बाह्यार्थसत्यत्ववादी यः बौद्धः तेन वक्तव्यम्। अन्ततो गत्वा वैभाषिकः इति सौत्रान्तिकः वैभाषिकः इति अन्तिमः स एव प्रपञ्चस्य भानं प्रत्यक्षभानम् अङ्गीकरोति, बाह्यं प्रपञ्चम् अङ्गीकरोति, तस्य प्रत्यक्षविषयत्वं च अङ्गीकरोति। तत्र चत्वारः वर्तन्ते खलु, तेषु मध्ये बौद्धानां सौत्रान्तिकः वैभाषिकः इति अन्तिमौ द्वौ। तत्र द्वावपि बाह्यं विज्ञानापेक्षया अतिरिक्तं प्रपञ्चम् अङ्गीकरोति। तयोर्मध्ये कः भेदः? सौत्रान्तिकस्य मते तु अनुमीयते इति उच्यते। सर्वम् अनुमेयं, सर्वम् अनुमेयम्। अपरस्य मते एव तत् प्रत्यक्षं, वैभाषिकस्य मते। तत्र विचारणीयं, परन्तु सन्निकर्षं विना यः अंशः तत्र भासते इत्युक्ते अस्माभिः कल्पनया उल्लिख्यते, एतत् सर्वं प्रत्यक्षस्य विषयः इति नोच्यते इत्येव। परन्तु तत् परैरपि नोच्यते खलु, नैयायिकैरुच्यते वा? परन्तु सन्निकर्षं स्वीकुर्वन्ति सर्वत्र, घटत्वांशे अन्येषु अंशेषु सन्निकर्षं स्वीकुर्वन्ति। पश्यामः, किञ्चित् एतादृशं कल्पयन्ति, तस्य मतस्य निष्कर्षः कर्तव्यः भवतु। एवं किञ्चित् अस्ति। अतः कल्पनांशः यः भासते तस्मिन् अंशे प्रत्यक्षस्य प्रमाणत्वं न वक्तव्यं, किन्तु यः धर्मी सन्निकृष्टः तस्मिन् धर्मी अंशे एव प्रत्यक्षस्य प्रामाण्यम् इति। एवञ्च प्रत्यक्षविषये एव इदं सविकल्पकं प्रमाण इति। अनुमितेस्तु सविकल्पकत्वेपि प्रमाणत्वं वक्तव्यम्, अन्यथा अनुमानस्य प्रामाण्यमेव न स्यात्। अनुमानविकल्पस्यापि अप्रामाण्यप्रसङ्गात् सामान्यादेः वस्तुत्वस्य साधयिष्यमाणत्वाच्च अतः प्रमाणमेव सविकल्पकम्। इदानीं तदुपरि उच्यते, ननु तथापि कथम् अस्य प्रत्यक्षशब्दवाच्यत्वम्, अस्य इत्युक्ते सविकल्पकज्ञानस्य कथं प्रत्यक्षशब्दवाच्यत्वं निर्विकल्पकव्यवधानेन साक्षात् अक्षजत्वाभावादिति। साक्षात् अक्षजत्वं निर्विकल्पकव्यवधानेन साक्षात् अक्षजत्वाभावात्। साक्षात् इन्द्रियसन्निकर्षेण विकल्पाः नैव भासन्ते इत्येव, इदमेव मया उक्तम्। इन्द्रियसन्निकर्षेण जायमानं तु धर्मिमात्रविषयकं निर्विकल्पकम्। अनन्तरं तादृशनिर्विकल्पकज्ञानात् सविकल्पकज्ञानं जायते इत्येव। इदं तु नैयायिकाः अपि स्वीकुर्वन्ति खलु एकम् इमम् अंशं। यतः प्रथमतः तत्र धर्मविषयकं निर्विकल्पकम् इति नोच्यते, धर्मविषयकं निर्विकल्पकं जायते इति उच्यते। निर्विकल्पकज्ञानात् अनन्तरमेव सविकल्पकं जायते इति तार्किकाणामपि सम्मतम्। यतः विशिष्टज्ञानस्य विशेषणज्ञानजन्यत्वनियमः। अतः घटत्वविशिष्टघटविषयकज्ञानात् पूर्वं घटत्व निर्विकल्पकं वर्तते इति स्वीकृत्य खलु इदं साधयन्ति। विशिष्टज्ञानं विशेषणज्ञानजन्यम् इति अस्ति। तद्वत् सविकल्पकज्ञानस्यापि निर्विकल्पकज्ञानजन्यत्वमेव इति। अवश्यं निर्विकल्पकज्ञानजन्यत्वं वक्तव्यं। तत्र यद् इदं चेत् निर्विकल्पकज्ञानं तदेव चक्षुषा जायते इति बौद्धाः वदन्ति, तत्तु नैयायिकाः न वदन्ति।
तथा नैयायिकाः न वदन्ति। तर्हि साक्षात् निर्विकल्पकमपि चक्षुषा जायते, सविकल्पकमपि चक्षुषा एव जायते इति तार्किकमतम्। एवं बौद्धमतं तु निर्विकल्पकमेव चक्षुषा जायते, तस्मात् निर्विकल्पकादेव पश्चात् सविकल्पकं जायते इति वदन्ति। ननु तथापि कथम् अस्य प्रत्यक्षशब्दवाच्यत्वं निर्विकल्पकव्यवधानेन साक्षात् अक्षजत्वाभावात्। साक्षात् अक्षजत्वं यत्र इत्युक्ते इन्द्रियसन्निकर्षजन्यत्वं यत्र वर्तते तत्रैव प्रत्यक्षत्वं वक्तुं शक्यते, तदेव प्रमाणस्य लक्षणं। तर्हि तत् कुत्र भवति? निर्विकल्पकज्ञाने एव भवति, सविकल्पके न भवति। कुतः? प्रमाणस्य लक्षणं प्रमायाः इति प्रमायाः इत्युक्ते प्रमाणशब्दः ग्रन्थे प्रयुज्यते, अस्माभिः तथा न वक्तव्यं, ग्रन्थे भवतु, अन्यथा श्रोतुं क्लेशः भवति। एवम् अस्तु। तर्हि प्रत्यक्षप्रमायाः लक्षणम् इन्द्रियसन्निकर्षजन्यत्वम् इत्येव उक्तम्। सन्निकर्षजन्यत्वे सति ज्ञानत्वमिति। तर्हि तत् कुत्र भवति? निर्विकल्पकज्ञाने एव भवति, न तु सविकल्पकज्ञाने। साक्षात् अक्षजत्वं निर्विकल्पके एव, निर्विकल्पकव्यवधानेनैव सविकल्पके आयाति इति कृत्वा सविकल्पकस्य प्रत्यक्षत्वं न उपपादयितुं शक्यते इति। तथापि कथं ननु तथापि कथम् अस्य प्रत्यक्षशब्दवाच्यत्वं निर्विकल्पकव्यवधानेन साक्षात् अक्षजत्वाभावात् परम्परया अक्षजस्य। यदि परम्परया अक्षजन्यज्ञानस्यापि प्रत्यक्षत्वं भवता उच्यते तर्हि अनुमानादीनामपि प्रत्यक्षत्वं स्यात् इति। तत्रापि किं परम्परया प्रत्यक्षत्वम् उपपादयितुं शक्यते। यत्र हेतुदर्शनानन्तरं व्याप्तिस्मरणं जातं, तदनन्तरं किम् अनुमानं क्रियते, तत्र किं परम्परया इन्द्रियजन्यत्वम् अस्ति इति कृत्वा तस्यापि अनुमानस्य प्रत्यक्षत्वं स्यात् अनुमितेः। तत्र परामर्शः मानसं ज्ञानमित्युच्यते, तज्जन्यत्वम् अनुमितेरस्ति। एवं परामर्शः मानसज्ञानं चेत् परामर्शस्य इन्द्रियजन्यप्रत्यक्षत्वमस्ति, मानसप्रत्यक्षत्वमस्ति, एवमेवं तज्जन्यत्वम् अनुमितेरस्ति इति कृत्वा परम्परया इन्द्रियजन्यत्वम् अनुमितेर् वक्तुं शक्यते। अनुमितिजनकपरामर्शजनकत्वम् इन्द्रियस्य अस्ति। इति अनुमितेरपि प्रत्यक्षत्वं स्यात्, अनुमितावपि प्रत्यक्षत्वव्यवहारः स्यात्। परम्परया अक्षजस्य प्रत्यक्षत्वे अनुमानादीनामपि प्रत्यक्षत्वप्रसङ्गात्। अनुमानादीनां नाम अनुमित्यादीनां मैवं सविकल्पकस्यापि निर्विकल्पकवदेव साक्षात् अक्षजत्वादिति। सविकल्पकस्यापि निर्विकल्पकवदेव साक्षात् इन्द्रियजन्यत्वं वक्तुं शक्यते इति। कथं वक्तुं शक्यते इत्युक्ते इन्द्रियजन्यत्वं नाम इन्द्रियसन्निकर्षस्य कुत्र कारणत्वम् अस्ति, कुत्र कारणत्वं नास्ति इति अन्वयव्यतिरेकादेव निश्चीयते इति कृत्वा सविकल्पकज्ञानं प्रति इन्द्रियसन्निकर्षस्य अन्वयव्यतिरेकात् कारणत्वं सिद्धं। तस्मादेव सविकल्पकस्यापि साक्षात् अक्षजत्वादेव प्रत्यक्षत्वव्यवहारः क्रियते इति। सविकल्पकस्यापि निर्विकल्पकवदेव साक्षात् अक्षजत्वात्। यथा आहुराचार्याः ताश्चेन्द्रियानुसारेण जायन्ते पञ्चकल्पनाः, यदि त्वा आलोच्य सम्मील्य नेत्रे कश्चित् विकल्पयेत् प्रत्यक्षं नैव मन्यन्ते तल्लौकिकपरीक्षकाः इति श्लोकः वर्तते। तत्र किं ताः पञ्चकल्पनाः इन्द्रियानुसारेण जायन्ते इति। इन्द्रियसन्निकर्षः वर्तते चेदेव पञ्चकल्पनाः जायन्ते, नो चेत् पञ्चकल्पनाः इत्युक्ते प्रत्येकं किं चाक्षुषप्रत्यक्षं किम् इति नास्ति वा? द्रव्यजादिगुणकर्मनामभिः तदेव इमाः पञ्चकल्पना। एवं द्रव्यत्वेन रूपेण दृश्यते, गुणत्वेन रूपेण दृश्यते। एवं इति द्रव्यत्वेन गुणत्वेन दृश्यते इति वा? द्रव्यविशिष्टतया जातिविशिष्टतया एवं नास्ति वा? द्रव्यविशिष्टतया जातिविशिष्टतया इति नास्ति वा? द्रव्यत्वेन दृश्यते, गुणत्वेन दृश्यते, जातिमत्वेन दृश्यते, नामवत्वेन दृश्यते। अस्तु।
तर्हि ताः पञ्चकल्पनाः इन्द्रियानुसारेणैव जायन्ते इति तत्र इन्द्रियेणैव इमे धर्माः अपि इन्द्रियेणैव गृह्यन्ते इत्येव तर्हि नाम इन्द्रियेण गृह्यते नाम न गृह्यते नाम इत्युक्ते नाम गृह्यते इति नाम न गृह्यते इति नाम गृह्यते इत्युक्ते कथं गृह्यते केनचित् उच्यते चेत् श्रोत्रेन्द्रियेण गृह्यते खलु तथा अन्यथा न गृह्यते अत्र व्यतिरेकदृष्टान्तं कथयति यदि तु आलोच्य सम्मील्य नेत्रे कश्चित् विकल्पयेत् प्रत्यक्षं नैव मन्यन्ते तल्लौकिकपरीक्षकाः नेत्रे सम्मील्य इन्द्रियसन्निकर्षं विना एतत् ज्ञानं यदि जायते तर्हि तत् प्रत्यक्षज्ञानमिति नोच्यते इदानीम् अनुमानस्थले हेतुदर्शनानन्तरं नेत्रसम्मीलनं जातं चेदपि अनुमितिर्जायते इति कृत्वा तत्र प्रत्यक्षत्वं नास्ति इति अथवा प्रत्यक्षत्वेन व्यवहारः नास्ति इति वक्तुं शक्यते सविकल्पकस्थले तथा नास्ति निर्विकल्पकज्ञानानन्तरं नेत्रसम्मीलनं जातं चेत् तत्र सविकल्पकज्ञानस्य उत्पत्तिरेव न भवति इति यदि तु प्रत्यक्षस्य उत्पत्तिर्न भवति एवं सविकल्पकप्रत्यक्षस्य उत्पत्तिर्न भवति इत्यस्य यदि तु आलोच्य सम्मील्य नेत्रे कश्चित् विकल्पयेत् नेत्रे सम्मील्य यदि कश्चित् विकल्पयेत् नैव नेत्रे सम्मील्य आलोच्य तथा नेत्रसम्मीलन अनन्तरम् एवमेव आलोचनं कृत्वा विकल्पान् सम्पादयति कश्चित् तर्हि नाम विकल्पान् स्मरति इत्यर्थः एवं स्मरति इति वा अन्विनोति इति वा तत्र प्रत्यक्षत्वं न मन्यन्ते एवं तत् प्रत्यक्षं नैव मन्यन्ते लौकिकपरीक्षकाः तद् प्रत्यक्षं नैव मन्यन्ते लौकिकपरीक्षकाः इत्युक्ते लौकिकाः इत्येव खलु न लौकिकाः परीक्षकाश्च ओ एवं वा सामान्यजनाः अपि न मन्यन्ते शास्त्रपण्डिताः अपि न मन्यन्ते इति अपि च परम्परया अक्षजत्वेपि इदानीं परम्परया अक्षजत्वे सति प्रत्यक्षत्वं प्रसङ्गात् इत्युक्तं प्रसङ्गः भवति इत्युक्ते प्रत्यक्षत्वेन व्यवहारः स्यात् इत्युक्तं तदपि न भवति इति उच्यते अपि च परम्परया अक्षजत्वेपि न अनुमानादिषु प्रत्यक्षत्वप्रसङ्गः कुतः पङ्कजादिषु इव योगरूढिस्वीकारेण अनुमानादिषु प्रत्यक्षशब्दस्य प्रवृत्तेः इदं कृत्वा चिन्तया समाधानम् आवश्यकं तथापि एवं तद् एवं वस्तुगत्या समाधानं तु उक्तम् इदानीम् एवमपि वक्तुं शक्यते इति पङ्कजादिषु यथा योगरूढिः वर्तते तद्वत् प्रत्यक्षशब्दस्यापि प्रत्यक्षशब्दमपि योगरूढिः इति योगरूढं शब्दोपि योगरूढः इति स्वीकुर्मः इति तर्हि यद्यपि यौगिकव्युत्पत्त्या अनुमाने नाम परम्परया अक्षरत्वम् अस्ति इति कृत्वा तत्र प्रवृत्ति अनुमितौ प्रवृत्तिः यद्यपि स्यात् तथापि रूढिः तत्र नास्ति इति कृत्वा किम् अनुमानादिषु प्रत्यक्षत्वव्यवहारः न भवति इति अनुमित्यादिषु प्रत्यक्षत्वव्यवहारः न भवति पङ्कजादिषु इव योगरूढिस्वीकारेण अनुमानादिषु प्रत्यक्षशब्दस्य अप्रवृत्तेः इदानीं प्रसङ्गात् योगरूढिः नास्ति इति गुरुमतं निरस्यते अत्र गुरुराह न पङ्कजादिषु रूढिरस्ति अवयवशक्त्यैव पद्मे वृत्त्युत्पत्तेः उपपत्तेः इत्युक्ते पङ्कजपदं योगरूढमिति नास्ति तत्र किं यौगिकत्वमेव वर्तते इति रूढिर्नास्ति न कल्पनीया इति कुतः न कल्प्यते इत्युक्ते तत्र अन्यत्र न प्रवर्तते इति पङ्कज पदं कुमुदादिषु न प्रवर्तते कुतः तत्र व्यवहारेव नास्ति इति तथा पङ्कजशब्दस्य व्यवहारः कुत्र वर्तते इत्युक्ते पद्मे एव वर्तते कुमुदादिषु नास्ति तस्मादेव तत्र न प्रवर्तते इत्युक्ते पङ्कजशब्दस्य कुमुदादिः अर्थः न भवति इति कुतः तत्र न तथा न व्यवह्रियते तावदेव इति इदं सम्यक् समाधानं भवति वा खण्डनं किम् खण्डनं तु सम्यक् एव इत्युक्ते शक्यतावच्छेदकम् अवश्यं पद्मत्वम् इति वक्तव्यम् इति पङ्कजशब्दस्य
अथवा इदमुच्यते चेत् किं पङ्कजनिकर्तृत्वं यदि शक्यतावच्छेदकं स्यात् तर्हि कुमुदादिष्वपि तस्य प्रवृत्तिः स्यात्। भवदुक्तरीत्या यदि यौगिकत्वमेव स्वीक्रियते तर्हि तत्र शक्यतावच्छेदकं किम् इति वक्तव्यं? पङ्कजनिकर्तृत्वम् इत्येव वक्तव्यं। तर्हि पङ्कजनिकर्तृत्वं यदि तत्र शक्यतावच्छेदकं स्यात् तर्हि कुमुदादिष्वपि प्रवृत्तिः स्यात्। तस्मात् जातं वा? तद्वारणाय रूढिः कल्पनीया इति। रूढिरपि कल्पनीया। मध्ये कश्चन अवान्तरविचारः इदानीम् उक्तः। एवम्। अत्र गुरोः मतम् अत्यन्तं स्वारस्यरहितम् इति भाति खलु? एवम्। परन्तु तथा न। अत्र वदामि गुरूणां प्राभाकराणां कः प्राभाकराणाम् आशयः कः इति योगरूढिर्नाङ्गीक्रियते इति। योगरूढिर्नाङ्गीक्रियते इत्युक्ते कः दोषो वक्तव्यः? पङ्कजपदस्य यदि केवलं योग एव अस्ति तर्हि कुमुदेपि प्रवृत्तिः स्यात्। तद्वारणाय संकोचः कर्तव्यः। तदर्थं रूढिरपि अङ्गीकर्तव्या इति किल वक्तव्यं। तत्र किं समाधानम् उक्तं? तथा न भवति, तत्र अप्रयोगात् इति। अप्रयोगात् इत्यस्य कः आशयः? शब्दस्य प्रयोगस्तु पूर्वपूर्वप्रयोगम् अनुसृत्य एव भवति लोके। कश्चित् शब्दः कथञ्चित् किञ्चित् परो भवति इति प्रतीयते चेदपि अस्माभिः तथा न प्रयुज्यते। पूर्वप्रयोगम् अनुसृत्य एव प्रायेण शब्दप्रयोगान् कुर्मः। अन्यथा किं भवति? इदानीं पश्यन्तु, योगमात्रेण यदि शब्दप्रवृत्तिः स्यात् तर्हि योगेन कुमुदेपि प्रवृत्तिः स्यात् इति तद्वारणाय यदि रूढिः कल्प्यते इति मन्यतां। भवता रूढिः कल्प्यते, कुत्र रूढिः कल्पनीया इति कथं निर्णीतं? तदुच्यतां। कुत्र रूढिः कल्पनीया? पङ्कजपदस्य व्यवहारानुरोधेन पद्मे एव कमले सत्यं कमले रूढिः कल्पनीया। कमले एव रूढिः कल्पनीया, पद्मे एव रूढिः कल्पनीया इति कथं निर्णीतं? व्यवहारानुरोधेन। पूर्व अभियुक्त व्यवहारानुसारेण अभियुक्तास्तु पङ्कजपदं कमले एव प्रयुञ्जते, न अन्यत्र, न कुमुदे इति कृत्वा कमले एव तस्य रूढिः इति कल्पनीयं खलु। एवञ्च रूढिकल्पनार्थम् अवश्यम् अभियुक्तानां पूर्वतनानां प्रयोगः अनुसन्धेयः इति स्थिते तद्धेतोरेव तद्धेतुत्वे मध्येति किं किं तेन इति न्यायेन तर्हि पूर्वप्रयोग एव नियामको भवतु इति। पूर्वप्रयोगम् अनुसृत्य एव रूढिं प्रकल्प्य अनन्तरं इति किमर्थं मध्ये रूढिकल्पनस्य उपयोगाभावात् रूढिकल्पनं कुत्र कर्तव्यम् इत्यत्र अपेक्षितः यः पूर्वप्रयोगः तमेव अनुसन्धाय भवान् प्रयोगं करोतु। तर्हि रूढिकल्पनं विनापि पूर्वप्रयोगाभावात् अन्यत्र न प्रयोक्तव्यम् इति अस्माभिः नियमः कर्तुं शक्यते। एवञ्च पूर्वप्रयोगस्यैव नियामकत्वसम्भवे रूढेर्नियामकत्वं मास्तु गौरवात् इति कृत्वा योगरूढं पदमिति नाङ्गीक्रियते। योग एव पर्याप्तः। एवञ्च रूढं यौगिकमिति द्वयमेव पदविभागः, द्विधा एव विभागः इति प्राभाकराणां मतम्। इदानीं एवं स्थिते इदानीं तत्र किञ्चित् स्वारस्यमस्ति। अन्यथा एतदुपरि खण्डनं कर्तव्यम्। केवलं तथा उच्यते चेत् तथा सम्यक् न भाति। तदेव एतस्य खण्डनं किं कर्तव्यम् इत्युक्ते एतत्तु सम्यक् इति भाति, परन्तु तथा न। वृत्तिरेव नियामिका इति। वृत्तेः शब्दप्रयोगस्तु वृत्त्या नियम्यते, वृत्त्या नियतः इति वक्तव्यम्। शब्दप्रयोग कः शब्दः कुत्र प्रयोक्तव्यः इत्यत्र वृत्तेरेव नियामकत्वम् अवश्यं वक्तव्यम्। अन्यथा कुत्रापि वृत्तिकल्पनमेव न स्यात्। वृत्तेः विचारशक्तिर्वा लक्षणा वा इत्यादि विचारः क्रियते खलु। इदानीं पश्यन्तु, लक्षणया अपि यत्र कुत्राचित् प्रयोगः न कर्तुं शक्यते, अप्रयुक्तलक्षणा स्यात्। तर्हि कुत्र लक्षणा इति तु तत्रापि पूर्वप्रयोगः आलोचनीयः इत्यादिकं स्यात्। तावता लक्षणा न कल्पनीया इति न, लक्षणा तु कल्पनीया एव। एवञ्च पदप्रयोगः कस्मिन् अर्थे इत्युक्ते पदपदार्थसम्बन्धे सम्बन्धस्तु वृत्त्या नियतः इति अवश्यं वक्तव्यम् इति कृत्वा पूर्वप्रयोगस्य साक्षात् नियामकत्वं नाङ्गीक्रियते। पूर्वप्रयोगस्तु वृत्तिकल्पनद्वारा नियामको भवति इत्येव वक्तव्यम्। अन्यथा अन्यत्र अतिप्रसङ्गो भवति इति उपपादनं कर्तव्यम्।
तद्विषये अग्रेपि विचारः अस्ति। एवञ्च पूर्वप्रयोगम् अनुसृत्य एव कर्तव्यं, परन्तु पूर्वप्रयोगम् अनुसृत्य रूढिः कल्पनीया। रूढिश्च वृत्तिविशेषः। शक्तिः द्वयथा, योगः रूढिश्च इति। तस्मात् वृत्तिं प्रकल्प्यैव शब्दार्थव्यवहारस्य नियमनं कर्तव्यं, न तु अप्रकल्प्य इति तु एकम् इदं कुर्मः। तथा च गौरवं सोढ्वापि वृत्तिकल्पनम् आवश्यकम्। अतः शक्यतावच्छेदकं निष्कर्तव्यं। शक्यतावच्छेदकनिष्कर्षाय वृत्तिकल्पनमेव आवश्यकम् इति कृत्वा वृत्तिकल्पनं क्रियते इति भाटः। तदेव पङ्क्तिं पठामि अत्र। परन्तु इदं वस्तुगत्या भाटमते स्थित्वापि पुनः खण्डदेवाचार्यः प्राभाकरमतमेव समर्थयन्ते। तेपि योगरूढिं नाङ्गीकुर्वन्ति। तर्हि लक्षणायाः कृते किमपि उच्यते वा? तत्र लक्षणायाः उच्यते, तदेव अस्मिन् विषये बहु वाक्यार्थविचारः अस्ति। अस्तु अस्तु, पङ्क्तिं पठामि। अत्र गुरुराह न पङ्कजादिषु रूढिरस्ति, अवयवशक्ति एव पद्मे वृत्त्युपपत्तेः, कुमुदादिषु अप्रवृत्तिस्तु तेषु अप्रयोगादेव भविष्यति इति तदयुक्तम्। पङ्कजशब्दस्य पद्मे वृत्तौ का सामग्री इति चिन्तायां योगमात्रस्य कुमुदादिष्वपि सद्भावेन व्यभिचारात् रूढिरपि सामग्रीत्वेन कल्प्य। का सामग्री इत्युक्ते का वृत्तिः इति चिन्तनीयं खलु इति। एवं का सामग्री इत्युक्ते कया वृत्त्या प्रयोगः इति वृत्तिचिन्ता अवश्यं कर्तव्या। शब्दः अस्मिन् अर्थे प्रयुज्यते इत्युक्ते कया वृत्त्या इति झटिति वक्तव्यं खलु। पूर्वप्रयोगानुसारेण मया अनुकरणं क्रियते इति न वक्तव्यं। कया वृत्त्या प्रयोगः योगेन इत्युक्ते तर्हि योगेन कुमुदेपि प्रयोगः अस्तु इति कश्चित् प्रयोगं कुर्वन् वारयितुं न शक्यः इति अशक्यः स्यात् इति। अत्र का सामग्री इति चिन्तायां योगमात्रस्य कुमुदादिष्वपि सद्भावेन व्यभिचारात् रूढिरपि सामग्रीत्वेन कल्प्य इति अस्याः पङ्क्तेः एवं शक्यतावच्छेदकं किम् इत्येव शङ्का इति रीत्यैव आचार्येण तत्र अस्तु, सत्यं तदपि सैव जिज्ञासा। शक्यतावच्छेदकं किम् इत्युक्ते कुत्र शक्तिः इत्येव खलु। एवं शक्यतावच्छेदकं किम् इति विचारः क्रियते इत्युक्ते शक्तिः कुत्र, वृत्तिः का इत्येव विचारः क्रियते। तात्पर्यं तदेव। शक्यतावच्छेदकं किम् इति वा जिज्ञासा भवतु, का वृत्तिः इति वा जिज्ञासा भवतु, विषयः समानः। तर्हि किं रूढिः अवश्यं कल्पनीया इति। कल्पनीया योगस्य प्रतीतो न हातुं शक्यः इति उभयसिद्धेः। योगस्य प्रतीतः नाम यौकिकः अपि भवति इति कृत्वा तस्य नाम तत् प्रतीयते चेत् एवं त्यक्तुं न शक्यते इति। तस्मात् योगरूढिशक्त्या निर्विकल्पकसविकल्पयोरेव प्रत्यक्षशब्दवाच्यत्वम्। यदि अवश्यं रूढि कल्पनीया तर्हि केवलं रूढं भवतु। किमर्थं योगरूढत्वम् इति पुनः पृष्टे। योगस्तु नास्ति इति कथं वक्तुं शक्यते। प्रत्यक्षशब्दवाच्यत्वं निर्विकल्पके सविकल्पके एव, न तु परम्परया अक्षजे अन्यत्र इत्युक्ते अनुमित्यादिषु न अक्षापेक्षाणाम् अपि अनुमानादीनाम् इति सिद्धं। नाम प्रत्यक्षशब्दवाच्यत्वं न अक्षापेक्षाणामपि अनुमानादीनाम् अनुमित्यादीनाम् इति सिद्धम्। इदानीं सविकल्पकस्य भेदः द्रव्यजादिगुणकर्मणामभिः पञ्चधा अद्य पर्याप्तम्। एवम्।